रामेत गोकुलगते प्रमदा प्रसक्ते हूतानुपेत यमुनादमने मदान्धे स्वैरं समारमति सेवकवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रकवासुदेवः नारायणोऽहमवतीर्ण इहास्मि भूमौ दत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायां दूतेत यातवति यादवसैनिकस्त्वं यातो ददर्शितवपुः किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्कमनल्पमूल्यश्रीकौस्तुभं मकरकुण्डलपीतचेलम् कालायसं निजसुदर्शन मत्स्यतोऽस्य कालानलोत्कर किरेण सुदर्शनेन शीर्षं चकर्तितममर्दितचास्य सैन्यं तन्मित्रकाशिपशिरोऽपि चकर्तकाश्यां जाड्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सः सायुज्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात् काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाणरणादिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत् तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्तमाशु विससर्जितकालचक्रम् अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हा हेति विद्रुतवती खलु घोरकृत्या रोषात् सुदक्षिणमदक्षिणचेष्टितं तं पुप्लोष चक्रमपि काशीपुरीमदाक्षीत् स खलु विविधो रक्षो गाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा कलतां गतः नरकसचिवो देशक्लेशं सृजन् नगरान्तिके झटिति हलिना युध्यन्नद्दा पभात तलाहतः साम्बं कौरव्यपुत्रीहरणनियमितं सान्त्वनार्ती कुरूणां यातस्तद्वाक्यरोषो धृतकरिनगरो मोचयामास रामः ते गात्याः पाण्डवेयैरिति यदुपृतनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा आनन्दचिन्मयने शरणं श्रीचोट्टानिकर भगवती अम्मये शरणं नारायणा अखिलगुरोर्भगवन् नमस्ते।